सुधासारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि वरसाम्नाय अवाप्यस्त्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुधलकलाश्रत्रिवलया त्रिरेकाभिः सार्धं तव चरणकोलापरिणताहं त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राकल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकोत्सुक्यात् अमरललना यान्ति मनसां तपोभिदृष्पापाम् मपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतसहां गलद्वेणीवन्दाहं कुचकलसविस्रस्तसिचयां हठात् त्रुट्यत् काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशत् विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामाप्युपरि तव पादाम्बुजयुगं शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणां स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वां कथमिव सतां सन्निदधते मधुक्षीरा द्राक्षां मधुरि मधुरीना फलितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्वदति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमनिशिलाभङ्गरुचिभिः वसिन्याज्याभिस्त्वां सहजननि संतिञ्चयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वी मरुनिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्यद् वनहरिणशालीननयना सहोर्वस्यावस्याः कति कति नगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससज्य संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्ति मङ्गेभ्यः किरनिपुरम्भामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पानां दर्पं समयति सकुन्ताधिपैवां ज्वरपृष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेका तन्वीं तपनससि वैश्वानरमयीं निषण्णां षण्णामाप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसां महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्दा ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसां
शरीरार्धं शम्भो रपरमपि सङ्केहृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णात च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता ह्येते स्वस्मन् मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितधृसां महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या क्रमनमसनाज्याहुतिविधिः प्रणामः संवेशं सुखमखिलमात्मार्पणदृशां सपर्यापर्याया स्तव भवतु यन्मे विलसितम् सुधामप्यास्वाज्यां प्रतिभयजवार्मृत्युहरणीं विपद्यन्ते विश्वे विदिशतमखाजाधिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न सम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभविदहां कठोरे कोटीरे स्खलसि जहि जम्भारि मुकुटं प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरनिमाध्याभिरभितो निषेव्ये नित्ये त्वां महमिति सदा भावयति यः किमाश्चर्यं त्रस्यत् त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजन विधिं चतुष्षष्ट्यातन्त्रैः सकलमतिसन्धाय भुवनं स्थितत्तत्सिद्धिः प्रसव परतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धाः अखिल पुरुषार्धैकघटनां स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरतरविः शीतकिरणः स्मरोऽहं सस्यक्रः तदनु च परामारहरयः अमीहुल्लेखाभिः तिसृभिरवरसानेषु घटितां भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकां भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतदाराहुतिशतैः शरीरं त्वं शम्भोः शिशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी त्रयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायं न हि परम् त्वमेव स्वात्मानं परिणमयुतं विश्ववपुषां चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशसि कोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचितां यमाराज्यं भक्त्या रविशशिशुची नाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं
शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्यायाञ्चा शशिकिरणसारूप्य सरणे विदूतां तद्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवित्कमल मकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणति यथा दत्ते दोषाद्गुणमखिल मध्यः पयैवां तव स्वादिष्टाने हुतवहमदिष्टाय निरतम् तमीरे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शैत्यातिमिरपरिपङ्क्तिः पुरनयां स्फुरन्नानारत्नाभरणपरिणग्धेन्द्रुधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरयां नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनक जननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैवं हिमगिरिसुते कीर्तयति यः सनीरे यच्छाया चुरन च सबलं चन्द्रसकलं धनुः सौनासीरं किमति न निबध्नाति दिशनाम् दुनोतु ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरनिरिव सीमन्तसरणिः वहन्ती सिन्धूरं प्रबलकबरी भारतिमिरां द्विषामृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यादलिकलभस स्त्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ बाध्यन्ते स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्याजुतिविमलमा भाति तव यः द्वितीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासाधुभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ चास्तगयति निगूढान्तरमुमे अहं सूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामन्ते सृजति रजनी नायकतया तृतीया ते दृष्टिधरदलित हेमाम्बुजरुचिभिः समाधत्ते सञ्जां दिवसनिशयोरन्तचरीं विशाला कल्याणी स्फुटरुचिः कृपाधाराधारे किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नामा व्यवहरन योग्या विजयते कवीनां सन्दर्भास्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेपा भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला वसूया संसर्गादलिकनयनं किञ्चिदरुणम् 50